श्रीगुरुभ्यो नमः तत्सत् ॐ गणानां त्वा गणपतिगं हवामहे कविं कविनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृन्नन्नुतिभिः सीदसादनम् श्रीमहागणपतये नमः एकदन्तं महाकायं लम्बोदरङ्गजाननं विघ्नविनाशकं देवं हिरम्भं प्रणमम्यहम् ॐ श्रीगुरवे नमः गुरुदेवाय विद्महे श्रीचैतन्यरूपाय धीमहि तन्नो गुरुप्रचोदयात् ॐ ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिम् द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वधी साक्षीभूतं भावतीतं त्रिगुणरहितं सद्गुरुं त्वं नमामि अखण्डमण्डलाकारं त्यप्तं येन चराचरम् दर्शितं येन तस्मै श्रीगुरवे नमः अज्ञानतिमिरन्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः नित्यं शुद्ध निराभासं निराकारं निरञ्जनं नित्यबोधं चिदानन्दं गुरुं ब्रह्मण मम्यहं गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवमहेश्वरः गुरुरेव परं ब्रह्म तस्मै श्रीगुरवे नमः मन्नथः श्रीजगन्नाथो मत्कुरुः श्रीजगत्गुरुः ममात्मा सर्वभूतात्मा तस्मै श्रीगुरवे नमः ओ सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोस्तु ते सृष्टिस्थितिविनाशानां शक्तिभूते सनातनी गुणाश्रये गुणमये नारायणी नमोस्तुते शरनागतदीनार्तपरि प्राण परायने सर्वस्य हरे देवी नारायणि नमोस्तुते अथ ललिता पञ्चकम् ओ प्रातः स्मरामि ललितावदनारविन्दं बिम्बाधरं पितुलमौक्तिकशोभिनाश आकर्णदीर्घनयनं मणिकुण्डलाढ्यं मन्दस्मितं मृगमदोज्ज्वलभालदेशम् प्रातर्भजामि ललिताभुजकल्पवल्लीं रक्ताङ्गुलीयलसदङ्गुलीपल्लवाड्याम् माणिक्य हेमवलयङ्गदशोभमानाम् पुण्रेक्षु चापकुसुमेषु श्रीनिदधानाम् प्रातर्नमामिलिताचरनारविन्दं भक्तिष्टदाननिरतं भव पद्मासना सुरनायक पद्मासनादिसुरनायकपूजनीयम् पद्मङ्कुशध्वज सुदर्शनलञ्छनाढ्यम् प्रातः स्तुवे परशिवं ललितां करुणानवद्याम् विश्वस्य सृष्टिविलयस्थितिहेतुभूतां विद्येश्वरि निगमवाङ्मनसातिदूरा प्रातर्वदामि ललिते तव पुण्यनाम कामेश्वरीति कमलेति महेश्वरीति श्रीशम्भवीति जगतां जननी परेति वाग्देवतेति वचसा त्रिपुरेश्वरीति यः श्लोकपञ्चकमिदं ललिताम्बिका यः सौभाग्यदं सुललितं पठति प्रभाते तस्मै ददाति ललिता झटिति प्रसन्ना विद्यां श्रियं विमलसौख्यमनन्तकीर्ते इति श्रीमत् शङ्कराचार्य कृतम् ललितापञ्चकं सम्पूर्णम् ओ तत्सत् ओ यदक्षरं परिभ्रष्टं मात्रहीनं च यद्भवेत् पूर्णं भवतु तत्सर्वं सुरेश्वरी ओ tat sat